नमो नमः मित्राणि किं भवन्तः जानन्ति वा वयं कुत्र आगतवन्तः भगिनी सिद्धपीठम्। एतत् स्थलं ज्ञानेश्वरादीनां भ्रातॄणां पर्णकुटीस्थलमस्ति इति योग्यं वा? आमामाम्। यदा एते सर्वेऽपि भ्रातरः समाजेन बहिष्कृताः त्यक्ताः तदा ते सर्वेऽपि अत्र निवासार्थम् आगतवन्तः, तेषां तपस्यां च आचरितवन्तः। अतः सिद्धबेटम् इति एतस्य स्थलस्य नाम। पश्यन्तु मित्राणि एषा एकाकी एव खादति। भगिनी ददातु। स्वीकरोतु। भगिनी ए भगिनी एषा का मर्कटी अस्ति किल?